त्रियै वासन्ते गायत्री गायत्री वासन्ते गायत्र्यै वासन्ते गायत्र्यै गायत्र्यै वासन्ते वासन्ते गायत्र्यै गायत्रं गायत्रं गायत्र्यै वासन्ते गायत्र्यै गायत्रम् गायत्र्यै गायत्रं गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रात् गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्रं गायत्रादुपागुं शुरुपागुं षर्गायत्र गायत्रं गायत्रं गायत्रादुपागुं शुः गायत्रादुपागुं शुरुपागुं षर्गायत्रात् गायत्रादुपागुं शुरुपागुं शोरुपागुं शोरुपागुं षर्गायत्रात् गायत्रादुपागुं शुरुपागुं पागुं शुरुपागुं शोरुपागुं शोरुपागुं शुरुपागुं शुरुपागुं श त्रिवृत्रिवृतपागुं शोरुपागुं शुरुपागुं शुरुपागुं श त्रिवृत् पागुं शुरित्युपागुं शुः पागुं शास्त्रिवृत्रिवृतपागुं शोरुपागुं शास्त्रिवृत्रिवृतस्त्रिवृतस्त्रिवृतपागुं रुपागुं शास्त्रिवृत्रिवृतः पागुं शुरित्युपागुं शुः त्रिवृत्रिवृतस्त्रिवृत्रिवृत्रिवृतोरथन्तरगोरथन्तर त्रिवृतस्त्रिवृत्रिवृत्रिवृतोरथन्तरं त्रिवृतोरथन्तरगोरथन्तरं त्रिवृतस्त्रिवृतोरथन्तरगोरथन्तरात् रथन्तरात् रथन् त्रिवृतस्त्रिवृतोरथन्तरगोरथन्तरात् त्रिवृतः रथन्तरात् रथन्तरात् रथन्तरगोरथन्तरगोरथन्तर वसिष्ठो वसिष्ठो रथन्तर रथन्तरगोरथन्तरगोरथन्तरात् वसिष्ठः परमिति रथं तरं रथन्तरात् वसिष्ठो वसिष्ठो रथन्तरात् रथन्तरात् वसिष्ठ ऋषिर् वसिष्ठो रथन्तरात् रथन्तर वसिष्ठ ऋषिः तरादिति रथं तरात् ऋषिर्वसिष्ठो वसिष्ठ ऋषि प्रजापतिगृहीतया प्रजापतिगृहीतया ऋषिर्वसिष्ठो ऋषि प्रजापतिगृहीतया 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 ऋषिरऋषिः प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतया ऋषिरऋषिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्राणं प्राणं त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्राणं प्रजापतिगृहीतयेति प्रजापति गृहीतया त्वया प्राणं प्राणं त्वया त्वया प्राणं गृह्णामि गृह्णामि प्राणं त्वया त्वया प्राणं गृह्णामि प्राणं गृह्णामि गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्राणमिति गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयमयं प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयं प्रजाभ्योऽयमयं प्रजाभ्यः प्रजाभ्योऽयं दक्षिणा दक्षिणायं प्रजाभ्यः प्रजाभ्योऽयं दक्षिणा प्रजाभ्य इति प्राजाभ्यः